नमो भगवते वासुदेवाय। श्रीशुक उवाच इति वैरोचनेर्वाक्यं धर्मयुक्तं ससूनृतं निशम्य भगवान् प्रेतः प्रतिनन्द्येदमब्रवीत्। श्रीभगवानुवाच वचस्तवैतज्जनदेवसूनृतं कुलोचितं धर्मयुतं यशस्करं यस्य प्रमाणं भृगवः साम्पराजे पितामहः कुलवृद्धः प्रशान्तः। न ह्येतस्मिन् कुले कश्चिन्निःसत्त्वः कृपणः पुमान् प्रत्याख्याता प्रतिश्रुत्य यो वादाताद्विजातये। न सन्ति तीर्थे युधि चार्थिनार्थिताः पराङ्मुखा ये त्वमनस्विनो नृपाः। युष्मत्कुले यद्यशसामलेन प्रह्रादवुद्भाति यथोडुपह्खे। यतो जातो हिरण्याक्षश्चरन्नेक इमां महीं प्रतिवीरन् दिग्विजयेनाविन्दत गदायुधः। यं विनिर्जित्य कृच्छ्रेण विष्णुः क्ष्मोद्धार आगतं नात्मानं जयिनं मेने तद्वीर्यं भूर्यनुस्मरन्। निशम्य तद्वधं भ्राता हिरण्यकशिपुः पुरा हन्तुं भ्रातृहणं क्रुद्धो जगामनिलयं हरेः। तमायान्तं समालोक्य शूलपाणिं कृतान्तवत् चिन्तयामास कालज्ञो विष्णुर्मायाविनाम्बरः। यतो यतो हन्तत्रासो मृत्युः प्राणभृतामिव अतोऽहमस्य हृदयं प्रवेक्ष्यामि पराग्दृशः। एवं स निश्चित्य रिपोः शरीरमाधावतो निर्विविशे सुरेन्द्र। श्वासानिलान्तर्हितसूक्ष्मदेहस्तत्प्राणरन्ध्रेण विविघ्नचेताः। स तन्निकेतं परिमृश्य शून्यमपश्यमानः कुपितो ननाद। क्ष्मान्द्यान् दिशः खं विवरान् समुद्रान् विष्णुं विचिन्वन्नददर्श वीरः। अपश्यन्निति होवाच मयान्विष्टमिदं जगत् भ्रातृहा मे गतो नूनं यतो नावर्तते पुमान्। वैरानुबन्ध एतावानामृत्योरिह देहिनाम् अज्ञानप्रभवो मन्युरहं मानोपबृंहितः। पिता प्रह्रादपुत्रस्ते तद्विद्वान् द्विजवत्सलः स्वमायुर्द्विजलिङ्गेभ्यो देवेभ्यो दात्स याचितः। भवानाचरितान् धर्मानास्थितो गृहमेधिभिः ब्राह्मणैः पूर्वजैः शूरैरन्यैश्चोद्दामकीर्तिभिः। तस्मात् त्वत्तो महीमीषद्वृणेऽहं वरदर्शभात्। पदानि त्रीणि दैत्येन्द्रसंवितानि पदा मम नान्यत्ते कामये राजन्वदान्याज्जगदीश्वरात्। नैनः प्राप्नोति वै विद्वान्यावदर्थप्रतिग्रहः। बलिरुवाच अहो ब्राह्मणदायादवाचस्ते वृद्धसम्मताः। त्वं बालो बालिशमतिस्वार्थं प्रत्यबुधो यथा। मां वचोभिः समाराध्य लोकानामेकमीश्वरं पदत्रयं वृणीते यो बुद्धिमान् द्विपदाशुषम्। न पुमान् मामुपव्रज्य भूयो याचितुमर्हति तस्माद्वृत्तिकरीं भूमिं वटो कामं प्रतीच्छ मे। श्रीभगवानुवाच यावन्तो विषयाः प्रेष्ठास्त्रिलोक्यामजितेन्द्रियं न शक्नुवन्ति ते सर्वे प्रतिपूरयितुं नृप। त्रिभिः क्रमैरसन्तुष्टो द्वीपेनापि न पूर्यते नववर्षसमेतेन सप्तद्वीपवरेच्छया। सप्तद्वीपाधिपतयो नृपा वैन्यगयादयः अर्थैः कामैर्गतानां तन्तृष्णाया इति न श्रुतम्। यदृच्छयोपपन्नेन सन्तुष्टो वर्तते सुखम्
नासन्तुष्टस्त्रिभिर्लोकैरजितात्मोपसादितैः पुंसोऽयं संसृतेर्हेतुरसन्तोषोऽर्थकामयोः यदृच्छयोपपन्नेन सन्तोषो मुक्तये स्मृतः यदृच्छालाभतुष्टस्य तेजो विप्रस्य वर्धते तत्प्रशाम्यत्यसन्तोषादम्भसेवाशुशुक्षणिः तस्मात् त्रीणि पदान्येव वृणेत्वद्वरदर्शभात् एतावतैव सिद्धोऽहं वित्तं यावत् प्रयोजनम् श्रीशुक उवाच इत्युक्तः सह सन्नाहवाञ्छातः प्रतिगृह्यताम् वामनाय महीं दातुं जग्राह जलभाजनम् विष्णवेक्ष्मां प्रदास्यन्तमुशना असुरेश्वरम् जानंश्चिकीर्षितं विष्णोः शिष्यं प्राहविदाम्बरः शुक्र उवाच एष वैरोचने साक्षाद्भगवान् विष्णुरव्ययः कश्यपाददितेर्जातो देवानां कार्यसाधकः प्रतिश्रुतं त्वयैतस्मै यदनर्थमजानता न साधु मन्ये दैत्यानां महानुपगतो नयः एष ते स्थानमैश्वर्यं श्रियन्तेजो यशश्रुतं दास्यत्याच्छिद्य शक्राय माया माणवको हरिः त्रिभिक्रमैरिमान् लोकान् विश्वकायः क्रमिष्यति सर्वस्वं विष्णवे दत्त्वा मूढवर्तिष्यसे कथम् क्रमतो गां पदैकेन द्वितीयेन दिवं विभोः खञ्चकायेन महतातार्तीयस्य कुतो गतिः निष्ठान्ते नरके मन्ये ह्यप्रदातुः प्रतिश्रुतम् प्रतिश्रुतस्य योनीशः प्रतिपादयितुं भवान् न तद्दानं प्रशंसन्ति येन वृत्तिर्विपद्यते दानं यज्ञस्तपः कर्म लोके वृत्तिमतो यतः धर्माय यशसेऽर्थाय कामाय स्वजनाय च पञ्चधा विभजन् वित्तमिहामुत्र च मोदते अत्रापि बह्वृचैर्गीतं शृणु मे सुरसत्तमः सत्यमोमिति यत्प्रोक्तं यन्नेत्याहानृतं हि तत् सत्यं पुष्पफलं विद्यादात्मवृक्षस्य गीयते वृक्षे जीवति तन्न स्यादनृतं मूलमात्मनः तद्यथा वृक्ष उन्मूलः शुष्यत्युद्वर्तते चिरात् एवं नष्टानृतः सद्य आत्मा शुष्येन्न संशयः पराग्रिक्तमपूर्णं वा अक्षरं यत्तदोमिति यत्किञ्चिदोमिति ब्रूयात्तेन रिच्येत वै पुमान् भिक्षवे सर्वमोङ्कुर्वन्नालङ्कामेन चात्मने अथैतत्पूर्णमभ्यात्मं यच्चनेत्यनृतं वचः सर्वन्नेत्यनृतं ब्रूयात् स दुष्कीर्तिश्वसन्मृतः स्त्रीषु नर्मविवाहे च वृत्त्यर्थे प्राणसङ्कटे गोब्राह्मणार्थे हिंसायान्नानृतं स्याज्जुगुप्सितम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे वामनप्रादुर्भावे 19विंशोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।